ॐ श्रीनारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्महामाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुगच्छते नारायणाख्यं वर्माः तदिदेहकमना शृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराश्चम्य सपवित्र उदन्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संहन्येद भय आगते पादयोर्जानुनोरुदरे हृद्यस्थोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विनश्यते। ॐ नमो नारायणेति विपर्यमयथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकान्तारं मङ्गुल्यङ्गुष्पर्वसु न्यषेधहृदयोङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युज्यान्नकारं सर्वसन्धिषु मकारमस्त्रोद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गफडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिर्भिर्युक्तमं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यानमं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचमर्षिगदेषु चापाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्तिर्यो मूर्त्यार्धो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्टव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयुथपारिः विमुच्यतो यस्य मट्टहासं दिशो विनेर्दुन्यपतंश्च गर्भाः रक्षत्वसो माध्वानि यज्ञकल्पः स्वदृष्टयोन्नीतधरोबराः रामोद्रिकुकृष्टेस्तविप्रवासे शलक्ष्मणोऽव्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हासात् दत्तस्य योगादथ योगनाथः पायाद गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् धयः शीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान्निर्यासदेशदात् धन्वन्तरिविर्घवर्मात् पात्वथात् द्वन्द्वधात् भयाद्रषभो निर्जितात्मा यज्ञश्च लोकाद्दवजाज्जनात्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात् कल्किः कलेकामलमात् पातु धर्मावनायोरुकृतावारः मा केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्वमात्तवेणुः नारायण प्राण उद्दात् शक्तिर्मध्यन्दिते विष्णुररीन्द्रपाणिः देवोपराह्ने मधुगोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उत्तरार्धरात्रे निशीथ एकोवतु पद्मनाभ श्रीवत्सधामा पररात्रैष प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलगत्म्यें प्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्निसैन्यमाशु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शन विष्पलिंगे निष्पीड्य जितप्रियासि कुष्माण्डवेनायकयक्षरोक्ष भूतग्रहाश्चूर्णचूर्णयानीन् त्वं यातु धान प्रमथ प्रेतमात्र पिशाच विग्रह घोर दृष्टीन्दरेन्द्र विद्राव वय कृष्णपूरितो भीष्मश्नोरे हृदयानि कंपयन् त्वं दिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम चिन्धि चिन्धि चर्मञ्च तत्र जाधै द्विषामौघना हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च शरीरसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो भूभोभ्य एव वा
सर्वाण्येतानि भगवान् नाम रूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्थो छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेद्भ्यो विक्षसेनो स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपायानयुधानिनः बुद्धिन्द्रियमनः प्राणान् पातु पार्षदभूषणाः। यथा हि भगवानेन वस्तुतः शब्दश्च यत् सत्यासत्यनानेन नः सर्वे यातु नासमुत्पाद्रवा यथैकात्माभ्युभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या दत्ते शक्ति स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षो दिक्षूर्ध्वमगः समन्तादन्तर्भगवान् नारसिंहः प्राहापयन् लोकभयं स्वनेन ग्रस्तसमस्तस्तेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्यञ्जसा येन दंशितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चितं भयं तस्य विद्यां धारयतो भवेत् राजस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गः जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्थिर्बिभ्रतो यत्र दिग्विजयः गगनान्यपतत् सद्यः स विमानो यवाकशिराः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्राश्यपाचीरसरस्वत्यां स्थान्त्वा धाम स्वमन्वगात्। श्रीशुकुवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः त्रैलोक्यं लक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् इति श्रीनारायणकवचं सम्पूर्णं। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्। ओम श्रीनारायणकवचं। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्महामाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपच्छते नारायणाख्यं वर्माः तदिदेहकमनाशृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराश्चम्य सपवित्र उदन्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संहन्येद भय आगते पादयोर्जानुनोरुदरे हृद्यस्थोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विनश्यते। ॐ नमो नारायणेति विपर्यमयथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकान्तारं मङ्गुल्यङ्गुष्पर्वसु न्यषेदहृदयोङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयो युज्यान्नकारं सर्वसन्धिषु मकारमस्त्रोद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गफडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिर्भिर्युक्तमं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यानमं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचमर्षिगदेषु चापाशान् दधानोऽष्टगुणोऽष्टबाहुः
जलेषु मा रक्षतु मत्स्यमूर्तिर्यो मूर्त्यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्ट्व्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयुथपारिः विमुच्यतो यस्य मट्टहासं दिशो विनेर्दुन्यपतंश्च गर्भाः रक्षत्वसो माध्वानि यज्ञकल्पः स्वदृष्टयोन्नीतधरोबराः रामोद्रिकुकृष्टेस्तविप्रवासे शलक्ष्मणोऽव्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हासात् दत्तस्य योगादथ योगनाथः पायाद गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् धयः शीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान् निर्यासदेशात् धन्वन्तरिविर्घवर्मात् पात्वथात् द्वन्द्वधात् भयाद्रषभो निर्जितात्मा यज्ञश्च लोकाद्दवजाज्जनात्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात् कल्किः कलेकामलमात् पातु धर्मावनायोरुकृतावारः मा केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्वमात्तवेणुः नारायण प्राण उद्दात् शक्तिर्मध्यन्दिते विष्णुररीन्द्रपाणिः देवोपराह्ने मधुगोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उत्तरार्धरात्रे निशीथ एकोवतु पद्मनाभ श्रीवत्सधामा पररात्रैष प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलगत्म्यें प्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्निशैन्यमाशु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शन विनुष्पलिङ्गे निष्पीड्य जितप्रियासि कूष्माण्डवेनायकयक्षरोक्षभूतग्रहाश्चूर्णचूर्णयानीन् त्वं यातु धान प्रमथ प्रेतमात्र पिशाच विग्रह घोर दृष्टीन्दरेन्द्र विद्राव वय कृष्णपूरितो भीष्मश्नोरे हृदयानि कंपयन् त्वं दिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम छिन्दि छिन्दि चर्मञ्च तत्र जाधै द्विषामौघना हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च शरीरसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो भूभोभ्य एव वा सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्थो छन्दोमयः प्रभुः रक्षत्वशेषकच्छेद्भ्यो विक्षत्सेनो स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपायानयुधानिनः बुद्धिन्द्रियमनः प्राणान् पातु पार्षदभूषणाः यथा हि भगवानेन वस्तुतः शब्दश्च यत् सत्यासत्यनानेन नः सर्वे यातु नासमुत्पाद्रवा यथैकात्माभ्युभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या दत्ते शक्ति स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विद्युक्षो दिक्षूर्ध्वमगः समन्तादन्तर्भगवान् नारसिंहः प्राहापयन् लोकभयं स्वनेन ग्रस्तसमस्तस्तेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्यञ्जसा येन दंशितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चितं भयं तस्य विद्यां धारयतो भवेत् राजस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गः जहौ स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्थिर्बिभ्रतो यत्र दिग्विजयः गगनान्यपतत् सद्यः स विमानो यवाकशिराः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्राश्यपाचीरशरश्रुत्यां स्तान्त्वा धाम स्वमन्वगात् श्रीशुकुवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः
त्रैलोक्यं लक्ष्मीं बुभुजे विनिर्जित्यं मृधेसुरान् इति श्रीनारायणकवचं सम्पूर्णं। हरिः ओं तत्सत्। हरिः ओं तत्सत्। हरिः ओं तत्सत्। ॐ श्रीनारायणकवचं। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्महामाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुगच्छते नारायणाख्यं वर्माः तदिदेहकमना शृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराश्चम्य सपवित्र उदन्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संहन्येद भय आगते पादयोर्जानुनोरुदरे हृद्यस्थोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विनश्यते। ॐ नमो नारायणेति विपर्यमयथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकान्तारं मङ्गुल्यङ्गुष्पर्वसु न्यसेद हृदयोङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युज्यान्नकारं सर्वसन्धिषु मकारमस्त्रुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गफडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नम इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिर्भिर्युक्तमं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यानमं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचमर्षिगदेषु चापाशान् दधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्तिर्यो मूर्त्यार्धो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्टव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयुथपारिः विमुच्यतो यस्य मट्टहासं दिशो विनेर्दुन्यपतंश्च गर्भाः रक्षत्वसो माध्वानि यज्ञकल्पः स्वदृष्टयोन्नीतधरो वराः रामोद्रिकुकृष्टेस्तविप्रवासे शलक्ष्मणोऽव्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्य योगादथ योगनाथः पायाद गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् धयः शीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान् निर्यासदेशात् धन्वन्तरिविर्घवर्मात् पात्वथात् द्वन्द्वधात् भयाद्रषभो निर्जितात्मा यज्ञश्च लोकाद्दवजाज्जनात्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात् कल्किः कलेकामलमात् पातु धर्मावनायोरुकृतावारः मा केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्वमात्तवेणुः नारायण प्राण उद्दात् शक्तिर्मध्यन्दिते विष्णुररीन्द्रपाणिः देवोपराह्ने मधुगोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उत्तरार्धरात्रे निशीथ एकोवतु पद्मनाभ श्रीवत्सधामा पररात्रैष प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलगत्में प्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्निशैन्यमाशु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शन विनुष्पलिंगे निष्पीड्य जितप्रियासि कुष्माण्डवेनायकयक्षरोक्षभूतग्रहाश्चूर्णचूर्णयानीन् त्वं यातु धान प्रमथत् प्रेतमात्र पिशाच विग्रह घोर दृष्टीन् दरेन्द्र विद्राव वय कृष्णपूरितो भीष्मश्नोरे हृदयानि कंपयन् त्वं दिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम छिन्दि छिन्दि
चर्मं च तत्र जाधै द्विषामौघना हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च शरीरसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो भूभोभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्थो छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेद्भ्यो विक्षसेनो स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपायानयुधानिनः बुद्धीन्द्रियमनः प्राणान् पातु पार्षदभूषणाः यथा हि भगवानेन वस्तुतः शब्दश्च यत् सत्यासत्यनानेन नः सर्वे यातु नासमुत्पाद्रवा यथैकात्माभ्युभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विद्युक्षो दिक्षूर्ध्वमगः समन्तादन्तर्भगवान् नारसिंहः प्राहापयन् लोकभयं स्वनेन ग्रस्तसमस्तस्तेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्यञ्जसा येन दंशितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चितं भयं तस्य विद्यां धारयतो भवेत् राजस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गः जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्थिर्बिभ्रतो यत्र दिग्विजयः गगनान्यपतत् सद्यः स विमानो यवाकशिराः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्राश्यपाचीरशरश्रुत्यां स्तान्त्वा धाम स्वमन्वगात् श्रीशुकुवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः त्रैलोक्यं लक्ष्मीं बुभुजे विनिर्जित्यं मृधे सुरान् इति श्रीनारायणकवचं सम्पूर्णं। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्। ॐ श्रीनारायणकवचं राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्महामाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुगच्छते नारायणाख्यं वर्माः तदिदेहकमनाशृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराश्चम्य सपवित्र उदन्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संहन्येद भय आगते पादयोर्जानुनोरुदरे हृद्यस्थोरसि मुखे सरस्यानुपूर्व्यादोङ्कारादीनि विनश्यते। ॐ नमो नारायणेति विपर्यमयथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकान्तारं मङ्गुल्यङ्गुष्पर्वसु न्यषेधहृदयोङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयो युज्यान्नकारं सर्वसन्धिषु मकारमस्त्रोद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गफडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिर्भिर्युक्तमं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यानमं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचमर्षिगदेषु चापाशान् दधानोऽष्टगुणोऽष्टबाहुः
जलेषु मा रक्षतु मत्स्यमूर्तिर्यो मूर्त्यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्ट्व्याधिमुखादिषु प्रभुः पायान्नृसिंहो सुरयुथपारिः विमुच्यतो यस्य मट्टहासं दिशो विनेर्दुन्यपतंश्च गर्भाः रक्षत्वसो माध्वानि यज्ञकल्पः स्वदृष्टयोन्नीतधरोबराः रामोद्रिकुकृष्टेस्तविप्रवासे सलक्ष्मणोऽव्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हासात् दत्तस्य योगादथ योगनाथः पायाद गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवात् दयःशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान् निर्यासदेशदात् धन्वन्तरिविर्घवर्मात् पात्वथात् द्वन्द्वधात् भयाद्रषभो निर्जितात्मा यज्ञश्च लोकाद्दवजाज्जनात्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात् कल्किः कलेकामलमात् पातु धर्मावनायोरुकृतावारः मा केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्वमात्तवेणुः नारायण प्राण उद्दात् शक्तिर्मध्यन्दिते विष्णुररीन्द्रपाणिः देवोपराह्ने मधुगोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उत्तरार्धरात्रे निशीथ एकोऽवतु पद्मनाभ श्रीवत्सधामा पररात्रैष प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलगत्में प्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्निशैन्यमाशु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शन विनुष्पलिंगे निष्पीड्य जितप्रियासि कुष्माण्डवेनायकयक्षरोक्ष भूतग्रहाश्चूर्णचूर्णयानीन् त्वं यातु धान प्रमथत् प्रेतमात्र पिशाच विग्रह घोर दृष्टीन्दरेन्द्र विद्राव वय कृष्णपूरितो भीष्मश्नोरे हृदयानि कंपयन् त्वं दिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम छिन्दि छिन्दि चर्मञ्च तत्र जाधै द्विषामौघना हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च शरीरसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो भूभोभ्य एव वा सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्थो छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेद्भ्यो विक्षत्सेनो स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपायानयुधानिनः बुद्धीन्द्रियमनः प्राणान् पातु पार्षदभूषणाः यथा हि भगवानेन वस्तुतः सद्दश्च यत् सत्यासत्यनानेन नः सर्वे यातु नासमुत्पाद्रवा यथैकात्माभ्युभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या दत्ते शक्ति स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमगः समन्तादन्तर्भगवान् नारसिंहः प्राहापयन् लोकभयं स्वनेन ग्रस्तसमस्तस्तेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्यञ्जसायेन दंशितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चितं भयं तस्य विद्यां धारयतो भवेत् राजस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गः जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्थिर्बिभ्रतो यत्र दिग्विजयः गगनान्यपतत् सद्यः स विमानो यवाकशिराः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्राश्यपाचीरसरस्वत्यां स्तान्त्वा धाम स्वमन्वगात् श्रीशुकुवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः
त्रैलोक्यं लक्ष्मीं बुभुजे विनिर्जित्यं मृधेसुरान् इति श्रीनारायणकवचं सम्पूर्णं। हरिः ओं तत्सत्। हरिः ओं तत्सत्। हरिः ओं तत्सत्। ॐ श्रीनारायणकवचं। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्महामाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकुवाच व्रतः पुरोहितोस्त्वाष्ट्रो महेन्द्रायानुपच्छते नारायणाख्यं वर्माः तदिदेहकमनाशृणुः। विश्वरूप उवाच धौताङ्घ्रिपाणिराश्चम्य सपवित्र उदन्मुखः कृतस्वाङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संहन्येद भय आगते पादयोर्जानुनोरुदरे हृद्यस्थोरसि मुखे सरस्यानुपूर्व्यादोङ्कारादीनि विनश्यते। ॐ नमो नारायणेति विपर्यमयथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकान्तारं मङ्गुल्यङ्गुष्पर्वसु न्यसेद हृदयोङ्कारं विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयो युज्यान्नकारं सर्वसन्धिषु मकारमस्त्रोद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गफडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षड्शक्तिर्भिर्युक्तमं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विद्यानमं सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचमर्षिगदेषु चापाशान् दधानोऽष्टगुणोऽष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्तिर्यो मूर्त्यार्धो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवामनोऽव्यात् त्रिविक्रमः केवतु विश्वरूपः दुर्गेष्टव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयुथपारिः विमुच्यतो यस्य मट्टहासं दिशो विनेर्दुन्यपतंश्च गर्भाः रक्षत्वसो माध्वानि यज्ञकल्पः स्वदृष्टयोन्नीतधरोबराः रामोद्रिकुकृष्टेस्तविप्रवासे सलक्ष्मणोऽव्यादभरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्य योगादथ योगनाथः पायाद गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारो वतु कामदेवात् धयः शीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मान् निर्यासदेशदात् धन्वन्तरिविर्घवर्मात् पात्वथात् द्वन्द्वधात् भयाद्रषभो निर्जितात्मा यज्ञश्च लोकाद्दवजाज्जनात्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात् कल्किः कलेकामलमात् पातु धर्मावनायोरुकृतावारः मा केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्वमात्तवेणुः नारायण प्राण उद्दात् शक्तिर्मध्यन्दिते विष्णुररीन्द्रपाणिः देवोपराह्ने मधुगोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे ऋषिकेश उत्तरार्धरात्रे निशीथ एकोवतु पद्मनाभ श्रीवत्सधामा पररात्रैष प्रत्युष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलगत्म्यें प्रमत् समन्ताद् भगवत्प्रयुक्तं दन्दग्निशैन्यमाशु कक्षं यथा वातसखो हुतासः गदे सनिस्पर्शन विनुष्पलिंगे निष्पीड्य जितप्रियासि कूष्माण्डवैनायकयक्षरोक्षभूतग्रहाश्चूर्णचूर्णयानीन् त्वं यातु धान प्रमथत् प्रेतमात्र पिशाच विग्रह घोर दृष्टीन्दरेन्द्र विद्राव वय कृष्णपूरितो भीष्मश्नोरे हृदयानि कंपयन् त्वं दिग्मधारा शिवरारि सैन्यमीश प्रयुक्तो मम छिन्धि छिन्धि
चर्मं च तत्र जाधै द्विषामौघना हरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च शरीरसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो भूभोभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्थो छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेद्भ्यो विक्षसेनो स्वनामभिः सर्वापद्भ्यो हरेर्नामरूपायानयुधानिनः बुद्धिन्द्रियमनः प्राणान् पातु पार्षदभूषणाः। यथा हि भगवानेन वस्तुतः शब्दश्च यत् सत्यासत्यनानेन नः सर्वे यातु नासमुत्पाद्रवा यथैकात्माभ्युभावानां विकल्परहितस्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनेव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षो दिक्षूर्ध्वमगः समन्तादन्तर्भगवान् नारसिंहः प्राहापयन् लोकभयं स्वनेन ग्रस्तसमस्तस्तेजाः मघवन्निदमाख्यातं वर्म नारायणात्मकं विजयस्यञ्जसा येन दंशितो सुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चितं भयं तस्य विद्यां धारयतो भवेत् राजस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गः जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्थिर्बिभ्रतो यत्र दिग्विजयः गगनान्यपतत् सद्यः स विमानो यवाकशिराः सवालखिल्यवचनादस्थिन्यादाय विस्मितः प्राश्यपाचीरसरस्वत्यां स्थान्त्वा धाम स्वमन्वगात्। श्रीशुकुवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः त्रैलोक्यं लक्ष्मीं बुभुजे विनिर्जित्यं मृधे सुरान् इति श्रीनारायणकवचं सम्पूर्णं। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्।